ఈ శ్లోకం చదువుట వలన అనారోగ్య సమస్యల నుంచి తప్పించుకునవచ్చును అస్మిన్ పరాత్మన్ అను పాత్మకల్పే త్వమిత్తముత్పిత పద్మయోని అనంతభూమా నిరుంది నిరుంధి వాతయవాస విష్ణు కృష్ణ अस्मिन् परात्मन्ननुपात्मकल्पे त्वमित्तमुत्तापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धिवातालय वासविष्णो कृष्णा अस्मिन् परात्मन्ननुपात्मकल्पे त्वमित्तमुत्तापितपद्मयोनिः अनन्तभूमा मम रोगरासिं निरुन्दिवातालय वासविष्णुकृष्णा अस्मिन् परात्मन्ननु पाद्मकल्पे त्वमित्तमुत्थापितपद्मयोनिः अनन्तपूमा मम रोगरासिं निरुन्दिवातालय वासविष्णुकृष्णा अस्मिन् परात्मन् ननु पाद्मकल्पे त्वमित्तमुत्तापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धिवातालय वासविष्णो कृष्णा अस्मिन् ननु पाद्मकल्पे त्वमित्तमुत्तापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धिवाता लय वासविष्णो कृष्णा अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्तमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धिवाता विष्णो कृष्णा। अस्मिन् परात्मन् ननुपाद्मकल्पे त्वमित्तमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धिवातालय वासविष्णो कृष्णा अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्तमुत् पितपद्मयोनिः अनन्तभूमा मम रोगरासिं निरुन्धिवातालय अस्मिन् परात्मन्ननुपात्मकल्पे त्वमित्तमुत्तापितपद्मयोनिः अनन्तभूमा मम रोगरासिं निरुन्दिवातालय अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमित्तमुत्तापितपद्मयोनिः अनन्तभूमा ममरोगरासिं। निरुन्धिवातालय वासविष्णो कृष्णा अस्मिन् परात्मन्ननुपात्मकल्पे त्वमित्तमुत्तापितपद्मयोनिः అనంతభూమాసి వాతాలయ వాస విష్ణు కృష్ణ ఈ శ్లోకాన్ని రోజుకి పదకొండు సార్లు చొప్పున నూటెనిమిది రోజులు చదవ చదవడం వలన అనారోగ్య సమస్యని పోగొట్టవచ్చును ఇది నిజంగా జరిగింది అందుకని ఈ నేను ఈ శ్లోకాన్ని మీకు వినిపిస్తున్నాను